श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनातुष्टस् स्थितप्रज्ञस्तदोच्यते श्रीभगवानुवाच प्रजहाति यदा कामान् प्रजहा प्रजाहा ह्रस्वमो प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् सर्वान् अनि मुन्दपलि तर्वात पार्थ राखि महाप्राणक्षमुवतु पार्थ अनि धा पलकूडतु सर्वान् पार्थमनोगतान् మూల శ్లోకానుసారము ఒకటవ చరణము చివరి అక్షము సగమునా రెండవ చరణము మొదటి అక్షము స రెండు కలిసి సంయుక్త అక్షముగా పలుకుతూ రెండు చరణములు కలిసి పాడాలి సర్వాన్ పార్థమనోగతాన్ ಆತ್ಮನ್ಯೇವಾತ್ಮನಾಷ್ಟ ಆತ್ಮನ್ಯೇ ನಾಕಿ ಯಾವತ್ತು ಆತ್ಮನ್ಯೇ ತುಷ್ಟ ಮೂರ್ಧನ್ಯ ಶಾಕಿ ಅಲ್ಪಪುರಾಣ ಟಾವತ್ತು ತುಷ್ಟ ಅನಿ ಮಹಾಪುರಾಣಕ್ಷಮ ಫಲಕೂಡುದುಷ್ಟಗೋಚ್ಚ आत्मन्येवात्मना तुष्टस् स्थितप्रज्ञस्तदोच्यते स्थि सा महाप्राणक्षमुत्थावतु स्थितप्रज्ञस् तामेदाघात स्थितप्रज्ञस् लेख स्थितप्रज्ञस् तदोच्यते तदोच्य चाकि यावत्तो तदोच्यते स्थितप्रज्ञस्तदोच्यते मूलश्लोकानुसारं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते